मंत्रात्मिका वा तत्र कुंडलिनी भवति। तो अस्मिन् कुंडलिन्याम् एव 3 4 5 6 7 8 10 इति दलानां स्थितिर्भवति। गुणयन्ति आत्मानं गुणयन्ति तत्तद् गुण तत्तत् गुणवती त्रिगुणा चतुर्गुणा पंचगुणा एवं गुणयन्ति कुंडलिनी एव यंत्रमंत्र देवतादि सकल जगन्मयी इति आह यदा त्रिगुणिता त्रिगुणयंत्र रूपिणी इत्यर्थः। आदौ त्रिगुण इत्यस्य अत्र प्रयोगक्रम दीपिकाकारेण त्रिगुण इति तु यंत्र मंत्र और देवता इति रूपेण इत्येव त्रिगुणम् इत्यस्य अर्थः कृतम्। तो कुंडलिन्यां यंत्रम मंत्रम और देवता त्रिश्रीणाम् अवस्थितिर्भवति। त्रिकोण संबंधान् त्रिबीजात्मकान् मंत्रान् अस्या विभूतित्वेन गणयन्ति कथयति शक्तिरिति गूढ़मूर्तिः शक्तिः तदा प्रतीयत इति अन्वयः। गूढ़मूर्तिः गुप्तमूर्ति प्रकटा मूर्तिः तु सर्वेभ्यः अवलोक्यते। ये अहम विवरणात् पठामि। यदि विवरणम और मूल प्रपंचसारः मनसि न स्थाप्यते उपस्थितं न स्यात् तर्हि प्रयोगक्रम दीपिकायाः अर्थः सम्यक् न लगति। मूर्तिस्ते जननी त्रिधाम घटिता स्थूलाति सूक्ष्मा परा वेदानां नहि गोचरा कथमपि प्राप्तुं नुताम आश्रये। नताम आश्रये ते मूर्ति त्रिधाम घटिता स्थूला सूक्ष्मा परा। स्थूला मूर्ति भवति देव्याः स्थूलमूर्त विग्रह यस्य ध्यान श्लोकम परा दिव्याः ध्यान श्लोकम वर्तते। स्तुमस्मां वाचम अव्यक्तां हिमकुंदेन्दुरोचिषां कदम्बमालां बिभ्राणाम् आपादतललंघिनीं। तो भवति भगवत्याः स्थूलं रूप प्रकटं रूप। तदनन्तरं भवति दिव्याः कुंडलिनी यद्वा मंत्रात्मकं नादात्मकं रूपं भवति। सूक्ष्म रूपम ततोपि सूक्ष्मतरं रूपं भवति गुप्त रूपम। तो भगवत्याः कुंडलिन्याः गूढ़मूर्ति गुप्तमूर्ति अत्र मूर्ति कामाग्नि नादात्मका नादात्मा कामः कामबीजं मध्यबीजं मध्यबीजानि मध्यबीजानि अग्निः वाग्भवः ऐङ्कारः मध्यमबीजं क्लीङ्कारः अन्त्यबीजं यद्वा शक्तिबीजं भवति सकार औकार सविसर्गः अनुस्वारः विसर्ग अनुस्वारात्मिका व तदा तां तारां तारमित्याहुः ओमात्मेति बहुश्रुता। एवं ये बहुश्रुताः जनाः तंत्रशास्त्रे ये पारंगताः सन्ति तेभ्यः सा पराशक्तिः तार इति पदेन निर्दिश्यते। तस्याः एव नाम तार भवति। तदा तां तारमित्याहुः ओमात्मेति बहुश्रुताः जना यद्वा बहुश्रुताः सा प्रसिद्धा बहुश्रुताः इति बहुश्रुताः एवं माओ यद्वा बहुश्रुताम् अत्र द्वितीयान्तं नास्ति। अत एव बहुश्रुताः जनाः तन्त्रागमेषु निष्णाताः तां भगवतीम् ओम इति आहुः। तामेव अपरे शक्तिं हर इम आत्मा इति च ब्रुवते। तो शक्ति प्रणवात्मिका भगवती केषाञ्चित् मते शक्ति प्रणवात्मिका केषाञ्चित् मते अन्येषां मते प्रणवात्मिका एव ओंकारात्मिका। ओंकारे भी अर्धवलयं भवति। अच्छा होता कः श्लोकः पठितः इदानीं पंच पंचाशत्तमः पंचानाम् अक्षराणां चेति मेदिनी सर्वत्र अनुषंगः। मेदिनी भेदिनी थी मेदिनी थी शैव पंचाक्षर पंच ब्रह्मादीनि पंचाक्षर पदेन संग्रहितानि तदस्माभिः पुराप्यसकृत् प्रोक्तं स्थूल प्रणवः भवति
तत्पुरुष ईशान वामदेव सिद्धिजात अघोर पंच ब्रह्म मंत्रान् आहत्य भवति स्थूलम स्थूल प्रणवः। सूक्ष्म प्रणवः भवति नकार मकार शिकार वाकार यकारः शैव पंचाक्षरस्य शिव पंचाक्षरस्य पंचाक्षराणि। ततोपि सूक्ष्मतरः भवति प्रणवः, तस्मिन् अकार उकार मकार अर्धेन्दु नाद इति पंचानां मात्राणां ग्रहणं भवति। सूक्ष्म सूक्ष्म प्रणवः। नादोत्तरवर्ती प्रणवः नाद बिंदु कला नाद नादांत शक्ति व्यापिनी उन्मनी समनी उन्मनी इत्यादीनाम् एव भवति गुप्तमूर्ति इति पदेन यत् प्रोक्तं पुरा शंकराचार्यवर्येण कामादिनादात्मा गूढ़मूर्ति प्रतीयते। सा गूढ़मूर्तिरेव भवति ध्यानैकगम्य वर्षमरुदादीनां पंचाक्षर वाच्यतया ग्रहण यद्वा नादपर्यन्तानां प्रणवशक्त्यंशानां ग्रहणम्। तो नादपर्यन्त नादे भवति सर्वेषां नादांत शक्ति व्यापिनी त्रयाणां शक्त्यंशानां नादे अंतर्भावः मन्यते। वर्णमरुदादीनां पंचाक्षरवाच्यतया ग्रहणम्। वर्ण मरुत् सर्वादो भवति जीवः स एष जीवो विवर प्रसूति प्राणे यासा मित्रा वरुण सदनात् उच्चरन्ति त्रिषष्टि वर्णान्नत्र प्रकटकरणैः प्राणसंगात् प्रसूता। वर्णानां प्राणानां चिदग्नेः और जीवस्य जीव रूपेण ये जीव चैतन्यम आहत्य भवति वर्ण मरुदादीनां पंचाक्षर वाच्यतया ग्रहणम्। एकः जीवः, द्वितीयः प्राणः, तृतीयः चिदग्निः, चतुर्थः वर्णाः और पंचमः प्राण मरुदादीनां पंचाक्षर वाच्यतया ग्रहणम्। यत उक्तम मुक्त विद्यार्थ रूपाणीति तदा कोशोर्मी रसभेदेन इत्यन्वयः। षट्कोशाः षडूर्मयः षड्रसाः अनेन कुंडलिन्या यत्र कुंडलिनी षड्वलया कुंडलिनी मन्यते तत् कुंडलिन्याम् एतेषाम् अन्तर्भावः भवति इति ऊहनीयम्। त्वगादिश बुभुक्षा पिपासादय षडूर्म षडक्षरादय इह मंत्राः। इदानीं सप्तवलयाकाराः ताम तदा ताम तारमित्य त्रिगुणा सा त्रिदोषा सा त्रिवर्णा सा त्रयी च सा त्रिलोका सा त्रिमूर्तिः सा त्रिरेखा सा विशिष्यते। एतेषां तारणात् तारः शक्ति तद तद्धृतिशक्तितः। तो एतेषां विभूति अंतराणि उक्त विद्यार्थ रूपाण्याः त्रिगुणा। तत्र यद्यपि यत्र प्रोक्तं त्रिचतु पंच षट् सप्त अष्ट दशश इति तत् अवान्तरभेदाः सन्ति, किन्तु मूलतः त्रिगुणात्मिका। यतो तर्हि एव त्रिपुरा भगवती कुण्डलिनी रूपेण आराध्यते। तथैव त्रिः नाम तत्र किं त्रिगुणा सा त्रिदोषा सा त्रिगुणा सत्वरजतम त्रिदोषा कफवात वित्ता त्रिवर्णा अकार उकार मकार और त्रयी विद्या ऋग्यजु सामरूपा त्रिलोका भूर्भुवः स्वलोका त्रिमूर्ति ही हरिहर ब्रह्मात्मिका ब्रह्म हरिहरात्मिका त्रिरेखा त्रिकोणस्य दक्षिण वाम और पृष्ठभागे या रेखा भवति एवं त्रिरेखात्मिका। एतेषां तारणात् तारः शक्तिस्तद्धृतिशक्तितः। एतेषां तारणात् एभ्यः अतीताया भगवती साधकम् एभ्यः परम्पारं नयति। अतएव भगवत्याः नाम तारणात्। तारत्रिधारणप्लवनयोः इति धातुः वर्तते। तारणं त्रिधातुः वर्तते। तारण द्वादशारणाख्यम् अविधत्ता इत्यपि द्वादशारणमन्त्रो वाचकम् एव। अत्र द्वादशारणमन्त्रेण ये पुरा अत्र द्वादशारणमन्त्रः ये भौवीजी स्मर्यते। जी स्वामी जन।
द्वादशाक्षरमन्त्र अत्र वासुदेवमन्त्रः नास्ति द्वादशाक्षरमन्त्रः। तो मन्ये षण्डवर्गमातृका एव द्वादशारण। किन्तु सवर्णमाचार्य सवर्णमात्रार्थरूपेण अभिप्रेतं मन्त्रान्तरवाच्योऽपि स्यात्। मूले अत्र दशधा अष्टधा तु स्पष्टम्, अष्टाक्षरादेव दे वाच्यतया अष्टप्रकृत्यादयः। एकस्तु अष्टप्रकृतिः भवति भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहंकार इति यमे भिन्ना प्रकृति अष्टधा। अपरे अमितस्त्वन्यां ये अपरा प्रकृति अष्ट प्रकारा भवति। अपरे अपरा इयम् इतस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूता महाबाहो ये इदं धार्यते जगत्। तो सा मूल प्रकृति जीव रूपाया भवति। का भवति अष्ट अष्ट नव नवधा अर्थात प्रकृति अपरा प्रकृति। ये परा प्रकृति अष्ट प्रकारात्मिका। और ये कहो ये कालिदास उक्ति किं वर्तते या हवि या च होत्री भट्ट जी स्मर्यते। देवी हाले विदत्तः प्रकृतिरिति यया प्राणिनः प्राणिवन्तः या सृष्टि सृष्टुराद्या वहति विधिहितं या हविर्या च होत्री। देवी काले विदत्तः प्रकृतिरिति यया प्राणिनः प्राणिवन्तः प्रत्यक्षाभिः प्रपन्नास्तनुभिरिति प्रत्यक्षाभिप्रपन्ना काव्येति वह पंचधा पिणता सुपुरे पौधा बीरा शाकुंतलम का है। और तदा पुनः सा इति इतना मदुगा की अभ्यास हवाचित चित्त अत्ता चुलानु अस्तियो कभी इस पर जनतुओ पैतृक भी कुछ बेखान दो अदर सादा इति प्रारंभ वात फरमा हुआ अट्ठ खड़ा बिता कर वाच्यतया तल प्रकृत्यानया इति के वस्तु स्तुति कालिदास को आ काव्य परिविहि वा गीता से भगवत योगत पकाओ भगवत्या वा गीता से लोग ने अपने तेरे में किसी मास्टर स्वामिपादात् या सृष्टि सृष्टुराद्या वहति विधिहुतं या हविर्या च होत्री। ये द्वे कालं विदत्तः श्रुति विषय गुणाया स्थिता व्याप्य विश्वम् यामाहु सर्वबीज प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु वस्ताभिरष्टाभिरीशा। अत्र कालिदासोस प्रकृति ही अपनी दिखा संबंध आज्ञा स्वामिपादा। कुंडलिन्याः कुंडलिन्यादि गुणसद्भावेपि त्रिचतुरादिगुणन अभिधाने अभिप्रायान्तरं दर्शयति। वस्य अभिप्रायस्य कोऽर्थः त्रिचतुः पंच षट् सप्त च अष्टादश दशतोऽपि द्वादश पंचादश भेदेन गुणयेत् क्रमात् तस्य गुणनं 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 किमर्थं क्रियते तत्र उच्यते मूलाधारं प्रसिद्धं मूलाधारे प्रसिद्धम अत्र मूलाधारे चतुर्दल पद में तस्य अभ्यन्तरे त्रिकोणं भवति। कौलिकानां मते त्रिकोणं भवति अष्टदल पद्मस्य स्वाधिष्ठान पद्मस्य अष्टदली त्रिकोणं भवति। अतएव त्रिकोणं त्रिगुणं त्रिः चतुः पञ्च इति पूर्वमेव प्रोक्तम्। स्वाधिष्ठानं मणिपूरकम् अनाहत विशुद्धि लंबिका इति एकं चक्रम्। आज्ञा
कला ब्रह्मरंध्र मूर्ध प्रदेश एवं आहत्य 1 2 3 4 5 6 7 अष्टौ अष्टचक्राणि भवन्ति अष्टौ और तत्र ब्रह्मरंध्र द्वादशांत और सप्तदशांत भैरव आहत्य भवति दश दशदलम् तेषु त्रिचतुः पंचेषु इत्यादि उक्त संख्या परिमिता वर्णाः स्युः तदाह तदाह अग्रे किं वर्तते ऋख ऋक् इति ऋख जी ऋष तत्र ये प्रपञ्च अनेनापि प्रश्नचिह्नम् एव दत्तम् जी सागर तदाहु ऋष इति इहापि स्पष्टं विवरणेऽपि स्पष्टं नास्ति तो तदाह ऋष इति तदाह ऋष इति अत्रापि मन्ये कश्चित् प्रमादः आगतः त्रिचतुरादि वर्णानाम् अन्त्यवर्णाः इह उपादीयन्ते अधिग्रहणाय इति ज्ञेयं द्वादश दलपदमे लवशादि अष्टवर्णाः विसर्जनीय जिह्वामूलीय उपोपध्वानीय दुस्पष्टवर्णाः उपोध्मानीय वर्णाश्च स्युः तथा अह अह कह पह चह टह तह अग्रे एवं स्वयं मोहनीय पंचाशद्दले सर्वांश्च वर्णान् स्मरेत पंचाशद्दले नात्र विसर्जनीयादि चतुर्वर्ण योगः तत्र विसर्जनीयादि चतुर्वर्णानां योगः न भवति विसर्जनीय वर्ज मात्रकाक्षराणि भवन्ति तत् तत् परिवारत्वेन उक्तां विभूतिम् इति अस्य परिवारत्वेन अस्य वाचां विभूतिः इति प्रोक्तं परिवारत्वेन ये परिवारित विग्रहम् इति आगमशास्त्रे वर्तते पंचाशदंश गुणिताथ यदा भवेत् सा देवी तदात्म विनिवेशित दिव्य भावा सौषुमण वर्तम सुशिरो धरनाद संघात पंचाशदीरयति पंक्तिश एव वर्णाम सा एव ये भगवती यथा सर्पादीनां फूत्कारः भवति तथैव नादात्मना यथा कुंडलिनी श्वसिति दंडाहत इवोरगी ततः नादः जायते नाद एव प्राणचिदग्नि संयोगेन वर्णाष्टक रूपेण आत्मानम् अभिव्यञ्जते और स एव नादः पंचाशद वर्णात्मकः सन् वैखर्यादि मध्यमा वैखर्यादि दशासु दशां प्राप्नोति इत्येव अत्र मातृकान्यासं विधाय वक्षमाणक्रमेण पीठन्यासं कृत्वा एव तो प्रणवांश ग्रहणं चिदग्निशिखारूपेण ये कोदकाः तदाह अथ विसर्गवर्जनीय मात्राः भवन्ति 50 तत्परिवारत्वेन उक्तां विभूतिं कर्णिकासु अकारादितारांश वाच्यतया इष्टदेवतादले
अष्टचाकारादि लिपि अष्टच अकारादि लिपि वर्णवाच्यतोया विभूतया इति ज्ञेयम्। तो तत्र ह्रस्व तत्र दीर्घान् विहाय दीर्घान् विसृज्य और षण्ढान् विसृज्य अष्टौ वर्णाः अवशिष्यन्ते। स्वरः प्रणवांशग्रहणं हृल्लेखांश विकल्पोपलक्षणम्। विलेखायाः विकल्पः उपलक्षणं प्रणवांशग्रहणं प्रणवे तु अकार उकारम् अकार अर्धमात्रा इति रीत्या त्रीणि अक्षराणि भवन्ति, किन्तु येषां मते हृल्लेखा भवति तत्र हृल्लेखाया विकल्पः विकल्पोपलक्षणं। तो ये शक्तिप्रणवम् उपासते तैः हृल्लेखायाः विकल्पः तेषां कृते हृल्लेखा भवति हकारः शिव इत्याहु रकार रेफः प्रकृतिरुच्यते और ईंकारस्तुतयोरैक्यं नादः ब्रह्म उदाहरतः बिंदु ब्रह्म स्वरूपिणम बिंदु ब्रह्म स्वरूपकम। तो हकार रकार ईकार तो केवलम ये शिवयोः एव तावत् प्रणवार्थत्वेन ग्रहणं कुर्वन्ति तेषां भवति वैकल्पिकम्। तदुक्तम् अकार उकार हरमाया वा इति। तो अकार उकार हरमाया तत्र अकारः तत्र अकार उकार हरमाया इति अकाराग्रे उकारे सति संहत्य येषां संहरेण अन्यत्र शास्त्रेषु तु उकारः प्रथमं भवति, उकारः पश्चात् मकारः तदनन्तरम् अकारः। एतान् आहत्य उमा इति मन्त्रस्य उद्धारः भवति। संहृत्य चिदग्निशिखारूपेण कुण्डलिनी अपि सर्वान् स्यूता भावनीया। यदा सा मूलाधारादि द्वादशान्ता अवधि सूक्ष्मतया अवस्थिता सति तत्तदाधारे तदा तथा गुणिता तत्तद विभूति पर्यन्तं प्रसरन्तीं विभावनीया इति। किंचिदेतदपि त्रिगुणितादिषु आशयान्तरम्। तो तत्र मूलाधारम् आरभ्य और द्वादशांत पर्यन्तं मूलाद कुंडलिनी सतत्वतार हृल्लेखादि त्रिपुरादि अभिमत मंत्रस्य तदुचित गुणेन उदयः तावद् भावनीय। तो तत्र संप्रदाय तत्सर्वं गुरुक्रमादेव आगच्छति। गुरुक्रमं विना गुरूपदेष्ट रीत्या हठयोग प्रदीपिकादौ एवं कुलार्णवेपि गुरूपदेष्ट रीत्या नादानुसंधानादि केनचित् अन्यतमेन उपायेन कुंडलिनीम् उत्थापयेत। तो गुरुणा यद्दिष्टं षट्निषत्तत्वात्मिका वा चतुर्वागात्मिका वा हृल्लेखात्मिका वा देवी भागवते देवी गीतायाम् अष्टमे अध्याये हृल्लेखात्मिका एव भगवती मूलाधारे चिन्तनीया इति लिखितम्। और क्वचित् तत्र त्रितारी एवं कुंडलिन्याः मंत्र ऐंकार ह्रींकार श्रींकार एवं मन्यते। तो एवं स्वगुरूपदिष्ट रीत्या एव त्रिगुणिता वा पंचगुणिता वा सप्तगुणिता वा इति ऊहनीयम्। कुंडलिनी कुंडलिनी सतत्वात् तार हृल्लेखा त्रिपुरादि अभिमत मंत्रस्य तदुचित गुणेन उदयः तावत् भावनीयः। यदा सा सप्तगुणिता शक्तिः कामाग्निनादात्मा इत्यादि युक्तम्। यदा सप्तगुणिता तदानीं तस्याः कुंडलिन्याः स्वरूपं भवति नादात्मा। यदानीं सप्तगुणिता तदानीं तार हृल्लेखयोः तदा भेदैः अहाद्यैः शान्ताद्यैर्भिद्यते तत्तभि पृथक्। तत्र ताराः अकार उकार मकार बिंदु शक्ति नाद शांत और हृल्लेखाया हकार रकार इकार बिंदु नाद शक्ति शांत अनेन एभ्यः एषां रूपेण सप्त प्रकारा कुंडलिनी जायते। ततः तस्योदित मंत्रस्य तदुचित संख्या सकल जगद रूपेण व्याप्तिः
अपि अनुसन्धातव्याः। तो कुण्डलिन्याः यदानीं यस्य यादृशं प्रपञ्चस्वरूपं कुण्डलिन्याः अन्तर्भावितं मन्यते, तदानीं तादृशो अर्थः कुण्डलिन्याः सप्तात्मकत्वम्, अष्टात्मकत्वं, नवात्मकत्वम् इत्यादि पदेभ्यः कुण्डलिन्याः तादृशं स्वरूपं ज्ञेयम्। अङ्गेभ्यो स्यात्तु सप्तभ्यः, ये सप्ताङ्गानि भवन्ति। शिरः सूक्ष्मादिस्थानवाचिकी इत्यादि उक्तं, तदेतदुभयार्थम् अभिमतपीठ मन्त्रपीठन्यासात् पूर्वमेव कार्यम् इत्यवबोद्धव्यम्। एवम् ऊह मन्त्रपीठन्यासादीनां पूर्वमेव करणीयम्। यद् वक्ष्यति मातृन्यासं विधाय वक्ष्यमाणक्रमेण पीठन्यासं कृत्वा। मातृकान्यासः तत्र मातृका हृदय शिरा शिखा कवच नेत्र अस्त्र इत्यादि मातृकान्यास कराङ्गुल्यादि करादिन्यासः। तदनन्तरम् अन्तरमातृका बहिर्मातृका। अस्य पूर्वमेव बहुप्रकारा मातृका प्रोक्ता। एकः भवति सानुस्वारा शुद्धमातृका, सविसर्गा और बिंदु अनुस्वार रहिता, विसर्ग अनुस्वार रहिता मातृका, विलोम मातृका, संहार क्रमेण और सृष्टि क्रमेण एवं बहुप्रकारा मातृका भवति। तासां सर्वासां न्यासादिकं स्वगुरु क्रमं यद्वा आश्रमादि अनुग्रहेण आश्रमादि अनुरोधेन यस्य यादृशः न्यासः भवति तत्सर्वं विधाय शिशुवाक्यगताक्षरन्यासानुसारेण इति शिशोर्वाक्यानि अपि अव्यक्तं प्रलपति। यदेतद् उक्तानि एकत् द्वित्रि अक्षरात्मकानि तद्गतानि अक्षराणि च मातृकायाः विकृतिरूपाणि अनित्या तेषाम् अनित्यः तेषां वाक्स्वरूपसङ्घातः तदनुसारेणैव इत्यर्थः। शिशु वाक्यगत अक्षरन्यासानुसारी। शिशुवाक्यगत अक्षर शिशु यदानी यदो हि शिशुः रुरुदिशोः शिशोः यदानीं वाचाम् उच्चारः भवति, वाक् मूलाधारा तो उपरि उपरि गच्छति, तो तदानीं तस्य प्राण चिदग्नि और तस्य संयोगेन तस्मिन्नेव संपूर्णं किं वाङ्मयं तत्र निगृहीतं बीजरूपेण अवस्थितं वर्तते। प्रायशः जनेभ्यः ये साम्प्रतिकानाम् एवं भवति कि बालकः किमपि न जानाति। अव्यक्तं तद्विदां लोके व्यक्ते भवति निश्चय इत्यस्य भङ्ग्या अस्य अर्थान्तर ऊहे अव्यक्तिवाचि तत्सर्वं निहितं भवति। वाचयति यथा अतः यः अपि उच्यते निटिलानन्दनाथेन शिशुवाक्यगत अक्षरन्यासानुसारेण शिशोर्वाक्यानि अपि अव्यक्तं प्रलभते। यदि एक उक्त्याः यदा इति उक्त्या अनेक द्वित्रादि अक्षरात्मकानि तद्गतानि अक्षराणि च मातृकायाः विकृति रूपाणि अनित्याः तेषां च वाक्यरूप संघातस्तदनुसारेण इत्यर्थः। यद्यपि शिशोः अव्यक्तायां वाचि तत्र यद्यपि अक्षरादीनां स्फुटतया तत्र न भवति उच्चारणं, किन्तु परमार्थतः तत्र उच्यते तदहरजातस्य अपि शिशोः वाक्य परावाक् तस्य मूलाधारे भवति शिशोः। अतएव तस्मिन् परायां परावाचि सम्पूर्णं 2, 3, 4, 5 अक्षरात्मकं प्रपञ्चं शाब्दी सृष्टिः सम्पूर्णं तस्मिन् निगृहीतं भवति। कुण्डलिनी तदवाक्यरूपं प्रणवहिल्लेखादि त्रिपुरादिरूपं च अवस्थानविशेषम् इत्यर्थः। तस्मिन् वाचि एव प्रणवहिल्लेखा त्रिपुरादि येषाम् अवस्थानं भवति। तर्हि एव जातकर्मे तस्य जातकस्य जिह्वाग्रे लिख्यते। प्रणवं विलिख्य वेदोऽसि इति कर्णे पितृणा मन्त्रः दीयते। भूस्त्वयि ददामि भुवस्त्वयि ददामि स्वस्त्वयि ददामि भूर्भुवस्त्वयि ददामि इति जातकर्म संस्कारे प्रणवस्य पूर्वमेव प्रणवस्तु प्राणिमात्राणां हृदये
नदति ओम इत्यंतर नदति नियतम यह प्रति प्राणी शब्दः तो तद्वद शिशोरपि अंतःकरणे वर्तते किंतु यदानी वर्णाक्षर शिक्षायाः अनन्तरं स्फुटतया वाचां विकासः भवति अगजटतपयशादीनाम् एक द्वि त्रि चतुः पञ्च अक्षराणां विकासः भवति तस्य पूर्वमपि शिशोः रुरुदिशोरपि शिशोः वाचि सम्पूर्णं वाङ्मयं निहितं भवति यद्यपि अच्छाई जातम गृह्यते अनुस्वार ग्रहणेत ग्रहेणेन एतदुक्तं प्रणवहिरिलेखारिमत्राणां तावत् न शिशु वाक्यत्वम् असंभवादेव किंतु तन्मूलभूता कुंडलिनी त्रिचतुरादि गुणन्य योगिनी तस्या एव स प्रणवहिरिलेखादि मंत्रोपि तत् शिशु वाक्यवद अवस्थान विशेष शिशोः ये नाम बम बम बेति यथा वागा अम्बा इति पदमपि सुष्ठु उच्चारणे असमर्थः तस्य वाचि द्वित्रि चतु अक्षरात्मिका वाक् तस्य परायां परावाचि मूलाधारे कथं भवति इति न वक्तव्यम् सामान्य शक्तिषु विशेष शक्तिवर्गाणां स्फुरताओ अपि यथा विवक्षमेव तत्तदर्थाकारेण स्थूलीभावं प्राप्नोति इति वाक्यशेषः नित्य सिद्ध मातृका अक्षर रूपेण अपि इति तर्हि अक्षरारंभस्य पूर्वं जनैः किं क्रियते माणवकम् आदाय तत्र मृत्तिकां प्रसार्य पटलोपरि तत्र माणवकस्य अनामिकां गृहीत्वा अनामिकया सर्वादौ लिख्यते ओम नमः सिद्धम् पश्चात् भवति आम् आम् ई उ ओ वर्णाक्षराणां संस्कारः तदनं भवति अक्षरारम्भे एवमेव भवति अन्यत् किमपि वा तत्र देशभेदेन आचार अत्र संस्कारभेदः अपि वर्तते अस्मदादीनां क्षेत्रेषु अक्षरारम्भे ओम नमः सिद्धम् इत्येव लिख्यते ओम नमः सिद्धम् इत्युक्ते नित्यसिद्ध मातृका अक्षर रूपेण मातृका नित्यसिद्धाः भवन्ति क्वचित् काश्मीरेषु तत्र ओम स्वस्ति सिद्धम् इत्यपि लिख्यते कुण्डलिनी हाँ भगवान् तत्र जिज्ञासा अस्ति एका यदि मातृकाः कुण्डलिन्यां स्वतः सिद्धभावेन स्थिताः तर्हि तेषाम् अभिव्यक्तिरपि स्वतः सिद्धभावेनैव स्यात् अक्षरारम्भस्य का आवश्यकता पार्थक्येन तत्र अक्षरारम्भस्य पार्थक्येन आवश्यकता भवति संस्कृतावाक् वर्णोच्चारणशिक्षायां तस्य समर्पकत्वं भवति यस्य वर्णस्य स्थूल सा एव वाक् मूलाधारे परावाक् रूपेण स्थिता इदानीं सा मध्यमादशां प्राप्नोति शब्दार्थयोः इदानीम् ईषत् पार्थक्यदशां प्राप्नोति सा एव वाक् मध्यमादशायां बुद्धिसंस्था यदानीं भवति तदानीं तत्तत् स्थान प्रयत्न यद्वा विवार संवार घोष प्राण अल्प प्राण महत् प्राण इत्यादि उच्चारण नियम पूर्वकं यदि वर्णाक्षराणाम् उच्चारणं स्यात् तेन अध्ययनं सिद्धं भवति स्वतः सिद्धभावेन कुतो न स्यात् अयमेव प्रश्नस्य मूलमस्ति आचार्य शिक्षकेन स्वतः सिद्धः वाक् भवति मूलाधारे अव्यक्तरूपेण स्वतः सैव वैखरी अन्या तु नास्ति एव वैखरी रूपेण सर्वेषु जीवेषु मूलाधारे स्वतः सिद्धा सा एव वाक् यदानीं मध्यमादशायां सा एव वाक् चिदग्नि और प्राणवायुः और वर्णानां संयोगेन उद्गच्छति उपरि गच्छति अर्थात वैखरी पर्यन्तं वैखरी सर्ववाचसु अस्ता इति लिखितम् स एष जीवो विवरप्रसूति प्राणेन घोषेण गुहां प्रविष्टः मनोमयं सूक्ष्ममुपैत्य रूपं
मात्रा वर्ण मात्रा स्वर वर्ण इति स्थविष्ठाः ततद मनोमयं रूपम् उपैत्य मनबुद्धिसंयोगेन साधकाः यद् बालकाः द्विजा ये वर्णाक्षर संस्काराः द्विजातीनां भवति तेषाम् अकारादिवर्णानां तत्र सार्थकत्वम् सार्थकाः भवन्ति पूर्वं तु सिद्धाः किन्तु अभिव्यक्तौ तेषां स्वतः सिद्धाः सन्तः अपि यदानीं वैखर्यादिदशासु उच्चारणं भवति तदानीं तेषां नित्यसिद्धस्वरूपः प्राकृतापभ्रंश यथा ये किं भवति येषां ये यरवाणा तरवाणा इति ये प्राकृतापभ्रंश कुहके वाचा ततः सिद्धरूपम् आच्छन्नं न स्यात् अस्य कृते अल स्वयमेव कुतो न अक्षरान् उच्चारयति आचार्य पूर्व संस्कारैः स्वयमेव सिद्धः सन् वाचाम् उच्चारयेत् अन्य सापेक्षता कुतः अन्य सापेक्षता वाचां स्वतः स्वरूपस्य एव परिष्काराय मन्ये तद्भवति संस्कारः अन्य सापेक्षता तत्र ताया निरक्षराणां ये वर्णाक्षर येषाम् अक्षरारम्भः नाभूत् ते बालकाः तेषां मातृकानां संयोगः यथा ये वेदे वर्तते वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितं वर्तते न कौशितकी तो वाङ् मनः इत्यनयोः बुद्धिपूर्वकं वाचां प्रयोगः भवति संस्कृत वाग्युतानां बुद्धिपूर्वकं वर्णाक्षराणाम् उच्चारणं भवति अन्येषां तु अन्योन्यकारितया अन्योन्य अनुकारितया अन्योन्य श्रवणेनैव तत् भवति तु तत् उपस्कारापेक्षा नास्ति लौकिकानां पदानाम् उच्चारणे संस्कारापेक्षा नास्ति किन्तु स्वतः सिद्धानां वर्णाक्षराणां यदु लौकिकेन प्राकृतापभ्रंशेन तस्य किं भवति आच्छादनं न स्यात् दूषणं न स्यात् इति कृत्वा एतदर्थम् एव उपकाराणाम् उपादेयता वर्तते तां विश्वरूपा पशवो वदन्ति तर्हि विश्वरूपा सर्वेपि पशवः वदन्ति किन्तु वर्णाक्षराणि तु तदा गुरुणा शिक्ष्यते अथवा पूर्वपुरुषेण शिक्षिते तदेव वर्णानाम् अभिव्यक्ति नान्यथा तर्हि स्वतः सिद्धभावानां शेषां सर्वेषां वर्णानां स्वतः अभिव्यक्ति स्यात् तत्र तरापेक्षा प्राकृतापभ्रंश कुहके वाचां स्वतः सिद्धस्वभावः आच्छन्नं न स्यात् इति कृत्वा अस्य कृते संस्कारापेक्षा अन्यथा तु ईश्वरानुग्रहेण वाचां क्वचित् तत्र कस्यचित् मुनेः सत्यव्रत इति मुनेः आख्याने आगच्छति तत्र गुरूपसदनं विना एव केनापि अशिक्षिताः सहसा तस्य वाचां स्वयमेव तत्र ईश्वरानुग्रहेणैव भगवत्या अनुग्रहेणैव तस्य वाचां संस्कारः जातः एवं स्वतः अपि भवति न भवति इति न वक्तव्यं किन्तु साधारणतया बालकः तत्र मातापि शिक्षिता न भवति प्राकृतापभ्रंशेन पिता एव क्वचित् कदाचित् संस्कृतेषु द्विजेषु दुपन्पत्य पिता एव भवति ग्रामीणेषु तत्र संस्कृतेभ्यः अपि प्राकृतापभ्रंश एव प्रायशः प्रयुज्यते एवं वर्णाक्षराणाम् उक्तं यथा शास्त्रम् उच्चारणं स्यात् तेन वर्णानः तेनैव वाचां सार्थक तत्र अर्थेन अन्वयः वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितम् आविराविरम हेतुवेदस्यम आनीतः यदि वागन्यद् स्यात् तस्य मनः अन्यत्र निपतिता अर्थस्फुरणा न भवति तो तर्हि वेदस्य एहि वेदस्यम आनीस्थः वेदस्य महातात्पर्यं कुतस्मात् उपस्थास्यति
एवं यो वै ब्रह्माणं विदधाति पूर्वं यो वै वेदांश प्रणोति तस्मै। अतः कश्चित् पूर्वपुरुषसम्बन्धः एव तत्र मल्ले वाचां तत्र वाचां संस्कारः नितराम् उपेक्षते प्रायशः यावत् केवलं लौकिक अपभ्रंश प्राकृत अपभ्रंश अपभ्रंश पर्यन्तं तु नास्ति बहु अ, तत्र भवद्रीत्या तत्र दृष्टानुकारितया श्रवणेनैव तत् केवलं ज्येष्ठान् पित्रे श्रुत्वा एव तत् फालकः अनुकरोति व्यवहारसापेक्षैव अवगतिः। व्यवहार सापेक्ष अवगतिरहो ये साम्प्रतिकानां वैयाकरणानाम् अन्त एवमेव वर्तते येषां मध्ये तु व्याकरणस्यापि आवश्यकता नास्ति स्वतः एव यदा फालकः किन्तु अत्र तत्र पारमार्थिकत्वं नास्ति किमपि एवं यः स्वतः वर्तते वाक् स्वतः सिद्धा तिलमिनी अपि स्वतः सिद्धा प्राणवायुः अपि सिद्धा प्राणवायुः प्राणः तद्भवति सर्वव्यापक दुःखात्मा ब्रह्माण्डव्याप्तः मा भवति निन्दशक्तिराविभाने पर आब्रह्मस्तम्भपर्यन्तं व्याप्तः प्राणवायुः मूलाधारे चिरग्निः भवति वर्णाक्षराणि भवति मात्रा वर्णसदनात् उच्चरन्तीं त्रिषष्टि इति साम्बपञ्चाशिकायां तत्र मित्र वर्णसदनात् प्राणसंयोगेन चिदग्निसंयोगेन त्रिषष्टिवर्णानाम् उद्गमः उद्भवः भवति उच्चरति तर्हि एव उच्चारः प्रोक्तः किन्तु स्वतः सिद्धः सन्नपि यथा तत्र किं प्रोक्तं शुद्धन्तःकरणबालकः गर्भे किमर्थं मां गर्भे निपतितः गर्भात् बहिः योनि प्रसववायुना किमर्थं मम उत्पीडनं भवति तत् सर्वं कर्मप्रसङ्गादिकं करतलगतामलगवत् स्पष्टतया जातं तदनन्तरं यदानीं जायते नालच्छेदनसमकालिकम् एव स मायया अभिभूयते और मायया अभिभूतः सन् स प्राकृतवत् रुदनादिकं करोति तस्य विवेकज्ञानम् आच्छाद्यते एवमेव रुदिशोरपि बालकस्य वर्णात् तत्र परादिक्रमेण वैखरीपर्यन्तां तत्र तस्य वाचां प्रसरः भवति किन्तु प्राकृत अपभ्रंश कुहके निमग्नः तस्य वाचां स्वतः सिद्धत्वे सति अपि तस्य संस्कारापेक्षः भवति संस्कारेण वाचां स्वतः मातृकाक्षराणां यथा समनुस्यूततया अवस्थितत्वात् नित्यसिद्धत्वं समनुस्यूततया नित्यसिद्धत्वं तत्र वर्तते संस्कृतानाम् अक्षराणां नित्यसिद्धत्वं वर्तते तर्हि एव तत्र ये अशिक्षिताः निरक्षराः भवन्ति ते तत्र कश्चित् आभणकं वर्तते आणामासीधम् असौ जनः आणामासीधं मात्रमपि न जानाति ओम नमो सिद्धम् इति मात्रमपि सम्यक् उच्चारणे असमर्थः भवति कः यस्य अक्षरारम्भः नाभूत् तो ओम नमो सिद्धम् इत्यस्य आणामासीधम् इति माभूत् इति कृत्वा अक्षरारम्भः अनिवार्यम् न तु 50 धा प्रगुणिता इत्येतदपि मातृकाक्षररूपेण एव अवस्थानं ततो तत्को अत्र विशेषः ननु तत्र शङ्का भवति 50 प्रगुणित इत्येतदपि मातृकाक्षररूपेण रूपेण एव अवस्थानं तत्र को अत्र विशेषः उच्यते अत्र 50 अक्षरमात्र लक्षणस्य अनित्यस्य शिशुवाक्यस्य मूलभूतायाः कुण्डलिन्याः अवस्थानं तद्वाक्यं मातृका च ये बहुधा शंका यह भी समाधीयते इह तु मातृका एव तदभिज्ञेन येन तेन पुनरुच्चार्यमाणायाः मूलभूतायाः कुण्डलिन्याः अवस्थानं सा एव मातृका इति विशेषः 50 अंशगुणिता इति अत्रैव स्पष्टमेतत् अथ सा यदा 50
अंशगुणिता भवेत् तदा पंचाशद ग्रहण पंचाशद वर्णानि ईरयति इति अन्वय ईरयति प्रेरयति वायुना वायुः प्राणवायुः उपरि उपरि पंचाशद वर्णान् उपरि प्रेरयति देवी शब्देन अचित्रशक्तेरपि कुण्डलिन्याः देवी शब्देन चित्शक्तेरपि कुण्डलिन्याः ज्ञानेश्वर्यादि योगितया स्वातन्त्र्यमुक्तम् तत्समर्थकतया आत्मविनिवेशित दिव्यभाव इत्येतत् पदं योजयति कथम् इत्यादिना विवृणोति प्रास्तचिदानन्दभावेन आत्मनि स्वरूपे ये अक्षरारंभ एव विद्यारंभः भवति क्या विद्यारंभः कश्चित् पृथक् भवति प्रायशः विद्यारंभ इत्यस्यैव पर्यायः अक्षरारंभः मन्यते ये बात दिव्यत्वम् अत्र दिव्यत्वं नाम असाधारणत्वं दिव्य शब्देन प्रकृतिरधिष्ठानभूतः पुरुषः दिव्य शब्द असाधारणत्वं तच्च अर्थः चिदानन्दलक्षणं यदा द्युशब्देन दीप्तिसर्गवचनेन चिदानन्दग्रहणम् दिव्यभवो दिव्य इति नित्यसिद्धं चैतत् तादात्म्यमेव बोधप्यम् दिवि भवो दिव्य इति नित्यसिद्धं तत्र दिव्यत्वम् एव सिद्धत्वम् इति अत्र प्रतिपाद्यते निखिलानन्दनाथेन यद्वा प्रागवर्णसङ्घातान्तररूपेण निष्पन्ना तद्विरत्य ततः स्वस्वरूपान्ततया प्रतिनिवृत्ता सती स्वाधिष्ठानचिदानन्दरूपपुरुषतां प्राप्नोति इति प्रतिपत्तव्यम् मन्त्रोदयसमये अपि अनुसन्धेयमेतत् चिदानन्दापत्तिस्तु वर्णानामपि चिदानन्द आपत्तिफलं तु वर्णानामपि तत्कलानुस्यूतत्वम् यतो वक्ष्यति यस्मात् प्राप्तचिदानन्दभावात् इत्यादि परासती कुण्डलिनी कथं स्थूलान् वर्णनी स्थूलवर्णान् वर्णानि ईरयति स्थूलवर्णान् ईरयति तत्र परासति कुण्डलिनी अतीव सूक्ष्म वर्णानां तु बहु स्थूलत्वं तो एतान् कथम् ईरयति इत्यत्र सौषुम्ण वर्तम सुशिरोदितनादसङ्गात् इत्युक्तम् सौषुम्णे वर्धमनि मूलाधारप्रदेशे स्थिता कुण्डलिनी तस्याः तद्वर्तमसु विराट मार्ग प्रक्रमभूता भूताद उदितेन नादेन स्वकार्यभूतेन यः संगः स्वात्मनो अवच्छेदः तस्मादिति स्यबलोपे ल्यबलोपे पंचमी संगम प्राप्य वर्णान् ईरयति इति संबंधः नादशब्देन पश्यन्ति मध्यमा भावस्थ स्थूलो नादो विवक्षितः यदाह पंच पश्यन्ति मध्यमा भाव इति श्वः तृतीयपटलस्य किमपि विचारः भविष्यति ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्म परमार्थावभासने नारायण